हरिः ओम् नमः सर्वेभ्यः। भाषापाकः द्वितीयः इति वर्गस्य अद्य सप्तमः पाठः। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। कृदन्तप्रकरणम् इदानीम् अधीयमानं वर्तते। तत्र अद्यतनपाठे केचन क्लिष्टाः विषयाः अस्माभिः अध्येतव्याः। बहूनि नूतनानि सूत्राणि सन्ति। केचन नूतनाः विषयाः अस्माभिः ज्ञास्यन्ते। अतः कृपया ध्यानं दत्त्वा अद्यतनपाठः श्रोतव्यः। प्रश्नाः सन्ति चेत् अन्ते एव प्रष्टव्याः। मध्ये मध्ये प्रश्नाः नानुमन्यन्ते। वर्गादनन्तरं पुनः एकवारं द्विवारं वा वीडियो अवश्यं द्रष्टव्यः श्रोतव्यः, येन सर्वेषाम् अपि नूतनविषयाणां समग्ररूपेण ज्ञानं सम्भवेत्। भाषापाकः द्वितीयः इत्यस्मिन् पुस्तके विद्यमानः 99-अधिकशततमः पाठः। अस्मिन् पाठे यत् तथा ण्यत् इत्येतयोः प्रत्यययोः किञ्चित् चिन्तनं कृत्वा तदनन्तरं भज इति धातोः विषये कश्चन विषयः प्रतिपादितः वर्तते। तत्र काचित् पीठिका आदौ अस्माभिः ज्ञेया। तत्र यत् तथा ण्यत् इति द्वौ कृत् सम्यक्प्रत्ययौ। तत्र अजन्तधातुभ्यः कर्मपदस्य निर्देशार्थम् अचो यत् इति सूत्रेण यत् इति प्रत्ययः भवति। यथा गै इति धातोः यत् इति प्रत्यये कृते गेय इति शब्दः सिद्ध्यति। कर्मपदस्य अत्र निर्देशः भवति। गेयं गीतम् इति उदाहरणम्। एवमेव ची धातोः चेयं, पी धातोः पेयं, दा इति धातोः देयम् इति भिन्नानि रूपाणि सिद्ध्यन्ति। एवमेव ऋकारान्तधातुभ्यः हलन्तधातुभ्यः च कर्मपदस्य निर्देशार्थं रुहलोरण्यत इति सूत्रेण ण्यत इति प्रत्ययः विधीयते। एतौ द्वौ अपि प्रत्ययौ इत्युक्ते अजन्तधातुभ्यः विहितः यत इति प्रत्ययः तथा च हलन्तधातुभ्यः ऋकारान्तधातुभ्यः विहितः ण्यत इति प्रत्ययः सामान्यरूपेण अस्माकम् अध्ययने य प्रत्ययः इति नाम्ना एव ज्ञायन्ते। अतः सर्वत्र अस्माभिः यत्र य प्रत्ययः इति सर्वं दृष्टम् अस्ति, तत्र अजन्तधातुभ्यः मूलरूपेण यत् इति प्रत्ययः, हलन्तधातुभ्यः मूलरूपेण ण्यत् इति प्रत्ययः इति तत्र कश्चन भेदः अस्ति। प्रक्रियायाम् अपि अग्रे भेदः विद्यते। यथा कृ धातोः ण्यत् प्रत्यये कृते कार्य इति शब्दः सिद्ध्यति। पठ धातोः पाठ्य इति हलन्तस्य उदाहरणम्। अनेनैव प्रकारेण हार्यं रुधातोः, तृधातोः तार्यं, लिखधातोः लेख्यं, वदधातोः वाद्यं, क्रीडधातोः क्रीड्यम् इति बहूनि उदाहरणानि सन्ति। अत्र ण्यत् इति प्रत्ययस्य कश्चन विशेषः अपि अस्माभिः इदानीं ज्ञेयः। तत्र हलन्तधातोः अन्ते यदि च इति वर्णः नो चेत् ज इति वर्णः विद्यते, तर्हि ण्यत् प्रत्ययस्य प्रक्रियायां चकारस्य ककारादेशः भवति, जकारस्य च गकारादेशः भवति। तत्र सूत्रं चजोः कूघिण्यतोः इति सूत्रमस्ति। अस्य सूत्रस्य अध्ययनं नावश्यकं, केवलं सूत्रं स्मर्तव्यम्। अनेन सूत्रेण ण्यत् इति प्रत्ययस्य उपस्थितौ चकारस्य ककारादेशः यथा पच इति अस्ति, तस्मात् ण्यत् इति प्रत्यये कृते पाच्य इति न भवति। चकारस्य ककारादेशे कृते पाक्य इति भवति। एवमेव वच इति धातोः वाक्य इति भवति।
चकारस्य कुत्वं कृतमस्ति। जकारस्य अपि गकारादेशः भवति। युज इत्यस्मात् योग्यम् इति भवति। भज इत्यस्मात् भाग्यम् इति प्रचलितः शब्दः इति सिद्ध्यति। अनेन प्रकारेण हलन्तधातुभ्यः ण्यत् प्रत्ययः अस्मिन् प्रत्यये कृते चकारस्य ककारादेशः जकारस्य गकारादेशः कुत्वम् इति अस्य व्याकरणे नाम दीयते। इदं कार्यं कृत्वा अग्रे रूपं सिद्ध्यति। अत्र अन्ते यद् उदाहरणं निर्दिष्टमस्ति भज इत्यस्य भाग्यम् इति भवति, तस्य विषये अस्मिन् लेखे अस्मिन् पाठे विशेषरूपेण अग्रे चर्चा कृता वर्तते। तत्पश्यामः। तत्र भज इति धातोः भाग्यम् इति भवति, तत्तु अस्माभिः दृष्टम्। यदि अयं भज धातुः वि उपसर्गेण सह प्रयुज्यते, वि उपसर्गपूर्वकः भज धातुः अयमपि हलन्तः, तत्र अपि रुहलोरण्यत इति सूत्रेण ण्यत् प्रत्ययः भवेत्। तत्र अपि अग्रे चजोः कुघिण्यतोः इति सूत्रेण जकारस्य गकारादेशः भवेत्। तत्सर्वं कृत्वा विभाग्यम् इति रूपं सिद्ध्यति। यथा भज इत्यस्य भाग्यं तथैव विभज इत्यस्य विभाग्यम्। परन्तु भाषायां विभाग्यम् इति शब्दस्य तादृशः प्रयोगः नैव दृश्यते। भाग्यम् इति तु अस्ति, परन्तु विभाग्यम् इति शब्दस्य तादृशः प्रयोगः न दृश्यते। अपि तु तत्र अष्टाध्याय्याम् एव सम्पूर्णरूपेण भिन्नस्थले तद्धितप्रकरणे पाणिनिना एकं सूत्रं निर्दिष्टम् अस्ति। द्विवचन विभज्योपपदे तरबीयसुनौ इति तत् सूत्रं पञ्चमाध्यायस्य तृतीये पादे वर्तते। अस्य सूत्रस्य अर्थः इदानीं नावश्यकः, परन्तु अस्मिन् सूत्रे सूत्रस्य निर्माणसमये पाणिनिना विभज्य इति शब्दः प्रयुक्तः अस्ति। दृश्यताम्। अत्र ण्यत् प्रत्यये कृते तदनन्तरं जकारस्य गकारादेशे कृते वस्तुतः विभाग्यम् इति भवेत्, परन्तु तादृशः प्रयोगः कुत्रापि न दृश्यते। अपि तु विभज्य इति प्रयोगः पाणिनिना कृतः अस्ति। अयं प्रयोगः कथं सिद्ध्यति इति चेत् वि उपसर्गपूर्वकाद् भज इति धातोः यत् इति प्रत्ययं कृत्वा अयं प्रयोगः सिद्ध्यति। पूर्वमस्माभिः दृष्टं यत इति प्रत्ययः केवलम् अजन्तधातुभ्यः, ण्यत इति प्रत्ययः हलन्तधातुभ्यः ऋकारान्तधातुभ्यः च, परन्तु अत्र भज इति धातोः अपि यत् प्रत्यये कृते एव विभज्य इति रूपं पाणिनिना निर्मितम् अस्ति। अतः अस्मिन् सूत्रे निर्देशसामर्थ्यात् वि उपसर्गपूर्वकाद् भज धातोः यत् प्रत्ययः भवति इति निर्णयः। तत्र वस्तुतः ण्यत् इति प्रत्ययस्य प्राप्तिः अस्ति, परन्तु यत् इति प्रत्ययः प्रयुक्तः दृश्यते। अतः वि उपसर्गपूर्वकाद् भज धातोः यत् प्रत्ययः भवति इति निर्णयः। इदानीम् एतद् निपातनरूपेण प्रयुक्तं रूपं सूत्रे एव अस्य निर्देशः क्रियते। अतः इदं निपातनम् अन्यान् तादृशान् प्रत्ययान् बाधते इति नागेशेन कश्चन सिद्धान्तः, काचित् परिभाषा परिभाषेन्दुशेखरे उक्ता अस्ति। परिभाषेन्दुशेखरः इति व्याकरणस्य क्लिष्टतमः ग्रन्थः। तस्य अध्ययनं नापेक्षते, परन्तु तत्र तस्मिन् ग्रन्थे विद्यमाना एका परिभाषा बाधकानि एव निपातनानि, सरला परिभाषा अस्ति। निपातनं बाधकरूपेण भवति इत्युक्ते निपातने यदि कश्चन प्रत्ययः वर्तते, तर्हि सः प्रत्ययः अन्यं प्रत्ययं बाधते इति अर्थः। अतः निपातनानि बाधकानि इति परिभाषाम् आश्रित्य अत्र दृष्टः
प्रयुक्तः स्वीकृतः निर्दिष्टः उपयुक्तः यत् प्रत्ययः ण्यत् प्रत्ययं नित्यं बाधेत। अतः वि उपसर्ग पूर्वकात् भज धातोः ण्यत् प्रत्ययः नैव भवति, यत् प्रत्यये कृते विभज्य इति रूपं सिद्ध्यति इति आशयः। अयमेव आशयः भिन्नेषु व्याख्यानेषु निर्दिष्टः अस्ति। सः विषयः अपि युष्माकं पुस्तके वाक्यरूपेण निर्दिष्टः वर्तते। न्यासकारः तत्र वदति, ननु च रुहलोरण्यत इति ण्यति कृते विभाग्य इति भवितव्यम्। वस्तुतस्तु ण्यत् प्रत्यये कृते किं भवेत्? विभाग्य इति भवेत्। परन्तु किं दृश्यते? विभज्य इति दृश्यते। कुत्र दृश्यते? द्विवचन विभज्योपपदे इति सूत्रे दृश्यते। तर्हि कथम् अयं निर्देशः इति चेत् निपातनाद् भवति इति अत्र न्यासकारः स्पष्टीकरोति। पदमञ्जर्याम् अस्मिन् सन्दर्भे स्पष्टरूपेण उच्यते, रुहलोरण्यत इति ण्यतः अपवादः। अत्र विद्यमानः यत इति प्रत्ययः ण्यत् प्रत्ययस्य अपवादरूपेण विधीयते। अतः अत्र विभाग्यम् इति नैव भवति, विभज्यम् इत्येव भवति इति आशयः। तत्त्वबोधिन्याम् अयमेव विषयः पुनः उक्तः अस्ति। रुहलोरण्यत इति ण्यति प्राप्ते तदपवादः यत इति निपात्यते। ण्यत् प्रत्ययः यदि भवेत् ण्यति चजोकु घिण्यतोः इति कुत्वेन विभाग्यम् इति स्यात्। सर्वत्र विभाग्यम् इति भवितव्यम्, विभाग्यम् इति स्यात्। अनेन प्रकारेण वर्णनमस्ति। कुत्रापि विभाग्यम् इति भवति इति निर्देशः नास्ति, अपितु पदमञ्जर्यां स्पष्टरूपेण विभाग्यं नैव भवति इति निर्देशः वर्तते। केवलात् भज धातोः तु अवश्यम् ण्यत् प्रत्ययः भवति इति पूर्वमेव दृष्टम्। अतः भाग्यम् इति शब्दः साधु, विभाग्यम् इति शब्दः कोशे अपि नैव दृश्यते। कुत्रचित् कृदन्तरूपमालायां धातुरत्नाकरे अपि विभाग्यम् इति रूपं निर्दिष्टम् अस्ति। तत्तु मुद्रणदोषरूपेणैव स्वीकर्तव्यम्। तत्र भाग्यम् इति शब्दः अस्ति इति स्वीकर्तव्यम्। अनेन प्रकारेण अत्र विभज्य इति शब्दस्य साधुत्वं प्रतिपादितम् अस्ति। तदनन्तरम् अस्मिन् एव लेखे विभज्यम् इत्यस्य स्थाने विभाज्यम् इति शब्दः भवेत् वा इति किञ्चित् चिन्तनं कृतमस्ति। यथा पठ इत्यस्य पाठ्य, वद इत्यस्य वाद्य, तत्र भज इत्यस्य भाज्य इति भवेत् वा इति प्रश्नं कृत्वा तादृशं तु नैव भवति। यतः ण्यत् प्रत्ययः भवति चेदपि चजोकुघिण्यतोः इत्यनेन कुत्वम् अवश्यं स्यात्। अतः तत्र यत् इति प्रत्ययः क्रियते चेत् विभज्यम्, ण्यत् इति प्रत्ययः कथञ्चित् क्रियते चेदपि विभाग्यम् इति भवेत्। विभाज्यम् इति कुत्रापि न भवति इति आशयः। अतः विभाज्य इत्यत्र किमस्ति? ण्यत् प्रत्ययः तु कृतः अस्ति, परन्तु कुत्वं कृतं नास्ति। तत्तु असमीचीनम्। अतः विभाज्यम् इति रूपं सर्वथा अनुचितम् इति आशयः। अयमेव बिन्दुः भिन्नेषु ग्रन्थेषु अपि प्रतिपादितः अस्ति। लोके विभाज्य शब्दस्य साधुत्वं चिन्त्यम् इति नागेशः अस्मिन् सूत्रे स्पष्टीकरोति। विभाज्यम् इति कुत्व अभावपूर्वकं रूपम् अप्रामाणिकम् इति कृदन्तरूपमालायाम् अपि दृश्यते। विभाज्य शब्दस्य स्मृतिषु प्रयुक्तस्य साधुत्वं चिन्त्यम्। स्मृतिषु कुत्रचित् विभाज्य इति शब्दः प्रयुक्तः अस्ति, श्रुतिषु इति न, स्मृतिषु कुत्रचित् विभाज्य शब्दः प्रयुक्तः अस्ति, तस्य साधुत्वम् अस्ति वा प्रायेण नास्ति इति अत्र पदमञ्जरीकारस्य आशयः। अनेन प्रकारेण पदमञ्जरी, उद्योतः, कृदन्तरूपमाला इतोपि कानिचन भिन्नानि
पुस्तकानि केचन भिन्नाः ग्रन्थाः अस्य विभाज्यशब्दस्य असाधुत्वं सम्यक् रूपेण प्रतिपादयन्ति। इति सति तत्त्वबोधिन्यां तु तत्त्वबोधिनी इति सिद्धान्तकौमुद्याः व्याख्यानं, पदमञ्जरी इति काशिकायाः व्याख्यानं। तत्र तत्त्वबोधिन्यां तु विभाज्य इति शब्दः कथञ्चित् समर्थितः दृश्यते, तस्य साधुत्वं कथञ्चित् ज्ञापितं दृश्यते। तत्र तत्त्वबोधिनीकारः किं वदति? विभाज्य शब्दस्य तत्र मूलरूपेण पदमञ्जरीकारस्य इदं वाक्यं किं वाक्यमस्ति? पदमञ्जरीकारस्य विभाज्य शब्दस्य स्मृतिषु प्रयुक्तस्य साधुत्वं चिन्त्यम्। विभाज्य शब्दः यद्यपि स्मृतिषु प्रयुक्तः दृश्यते तथापि सः असाधु इति पदमञ्जरीकारस्य वाक्यं। तद् वाक्यम् उद्धृत्य इदं वाक्यम् अनुचितम् अस्ति इति तत्त्वबोधिन्यां प्रतिपाद्यते। अतः तत्त्वबोधिनीकारः किं वदति? विभाज्य शब्दस्य स्मृतिषु प्रयुक्तस्य साधुत्वं चिन्त्यम् इयं सम्पूर्णा पङ्क्तिः इति हरदत्तोक्तिः पद्मञ्जरिकारस्य उक्तिः चिन्त्या। इत्युक्ते हरदत्तेन यत्किमपि उक्तं तद् असाधु, अतः विभाज्य शब्दः साधु एव इति तत्त्वबोधिनीकारस्य मतम्। कथं तर्हि विभाज्य शब्दः साधुत्वं प्राप्नोति इति चेत् सः किं वदति? भज धातोः णिच् इति प्रत्ययः क्रियते। भज धातोः णिच् इति प्रत्ययः क्रियते चेत् भाजी इति आतिदेशिकधातुः सिद्ध्यति। भाजयति, भाजयतः, भाजयन्ति इति रूपाणि भाजी इति आतिदेशिकधातुः सिद्ध्यति। इदानीं भाजी इति अजन्तः धातुः, अतः अचो यत् इति सूत्रेण तस्मात् यत् प्रत्ययः भवेत्, एतादृश यत् प्रत्यये कृते भाज्य नो चेत् विभाज्य इति रूपम् अवश्यं भवेत्। तत्र चजोकु घिण्यतोः इत्यनेन कुत्वं न सम्भवति, यतः सः हलन्तः धातुः नास्ति, अपि च ण्यत् प्रत्ययः अपि नास्ति। अतः तत्र कुत्वस्य न काचित् आपत्तिः। अतः णिच् प्रत्यये कृते तदनन्तरम् अचो यत् इति सूत्रेण अवश्यं यत् प्रत्ययः भवति। तर्हि णिच् प्रत्ययः क्रियते चेत् तत्र प्रेरणार्थः इति भिन्नः अर्थः भवेत् इति प्रश्नः क्रियते चेत् स्वार्थे अपि णिच् प्रत्ययः सम्भवति इति अस्माभिः पूर्वेषु वर्गेषु बहुवारं दृष्टमेव। निवृत्तप्रेषणात् धातोः प्राकृतेऽर्थे णिजुच्यते इति भर्तृहरेः वाक्यमपि अस्माभिः बहुवारं दृष्टम्। अतः अनेनैव वाक्येन भज धातोः स्वार्थे णिच् प्रत्ययः क्रियते, तथा च तस्मादनन्तरं यत् इति प्रत्ययः अवश्यं सम्भवति इति तत्र तत्त्वबोधिनीकारस्य मतम्। अतः तत्त्वबोधिनीकारः विभाज्य इति पदं कथञ्चित् समर्थयति। विभाज्य शब्दस्य स्मृतिषु प्रयुक्तस्य साधुत्वं चिन्त्यम् इति हरदत्तस्य उक्तिः चिन्त्या ण्यन्तात् अचो यत् इति विभाज्यम् इति रूपसिद्धेः। विभाज्यम् इति शब्दः ण्यन्तात् अवश्यं सिद्ध्यति, परन्तु तत्र स्वार्थे णिच् अस्ति इति अत्र तत्त्वबोधिनीकारस्य मतम्। अतः सः अग्रे वदति न च अत्र अर्थभेदः शङ्क्यः। मूलधातोः अर्थः भिन्नः, प्रेरणार्थे प्रयुक्तस्य धातोः अर्थः भिन्नः इति अर्थभेदः भवति इति अत्र न चिन्तनीयम्। किमर्थमिति चेत् भर्तृहरणा किमुक्तं? निवृत्तप्रेषणात् धातोः प्राकृतेऽर्थे णिजुच्यते। मूलः यः अर्थः तस्मिन् अर्थे अपि अवश्यं णिच् प्रत्ययः भवति इति अत्र भर्तृहरेः आशयः। णेरणौ इति सूत्रे तत्र भाष्ये अपि इदं सर्वं वर्तते। अतः निवृत्तप्रेषणात् धातोः प्राकृतेऽर्थे णिजुच्यते इति सूत्रेण इति णेरणौ इति सूत्रे व्युत्पादनात् अत्र स्वार्थे णिच् प्रत्ययः अवश्यं भवति इति अत्र तत्त्वबोधिनीकारस्य आशयः। एतत् सर्वम् उक्त्वा भवतां पुस्तके इदमपि अग्रे उक्तमस्ति यत् केवलम् एकस्मिन्नेव व्याख्याने इदं स्पष्टीकरणं वर्तते।
अन्यानि व्याख्यानानि अस्मिन् विषये किमपि न प्रतिपादयन्ति। अतः इयम् एकदेशी उक्तिः, वन साइडेड आर्ग्युमेंट, एकदेशी उक्तिः अस्ति, केवलम् एकस्यैव पण्डितस्य मतं, न च सर्वेषां पण्डितानाम् इति अत्र ग्रहणं कर्तव्यम्। अतः एतत् सर्वं सिद्धान्तरूपेण नैव स्वीकर्तव्यम्, अपि तु वन साइडेड आर्ग्युमेंट, एकदेशी उक्तिः इति रूपेण अस्य ग्रहणं करणीयम्। प्रयुक्तानाम् अन्वाख्यानस्य वा अयं प्रपञ्चः यत्र कुत्रचित् विभाज्य इति शब्दः स्मृतिषु दृश्यते तस्य कथञ्चित् समर्थनं कृतमस्ति। अस्माभिः तु अस्य शब्दस्य प्रयोगः नैव कर्तुं शक्यते इति अत्र आशयः। अनेन प्रकारेण अस्मिन् लेखे विभज्य तथा विभाज्य इति द्वयोः शब्दयोः साधुत्वस्य विषये चर्चां कृत्वा विभज्य इति पदस्य साधुत्वं, विभाज्य इति पदस्य असाधुत्वं च प्रतिपादितं दृश्यते। अत्रैव भवतां पुस्तके विद्यमानस्य 99-शततमस्य पाठस्य अध्ययनं समाप्तम्। भाषापाकः द्वितीयः इत्यस्मिन् पुस्तके विद्यमानः 1,200तमः अन्तिमश्च पाठः खल् इति प्रत्ययस्य विषये किञ्चित् विवरणं ददाति। तत्र खल् इति कृत् प्रत्ययः विशेषरूपेण लभ इति धातोः, लभप्राप्तौ इति धातोः सुखेन नो चेत् दुःखेन इत्यस्मिन् अर्थे विधीयते। कः अर्थः? सुखेन लभ्यते तत् इत्यस्य निर्देशार्थं सु इति उपसर्गपूर्वकात् लभधातोः खल् इति प्रत्यये कृते सुलभ इति सिद्ध्यति। सु उपसर्गः, लभ इति धातुः, खल् प्रत्यये खकार लकारस्य इत्संज्ञा, तयोः लोपः भवति, अ इत्येव अवशिष्यते। सु प्लस् लभ प्लस् अ सुलभ इति भवति। अनेनैव प्रकारेण दुःखेन लभ्यते तद्दुर्लभ इति अपि रूपं सिद्ध्यति। एतादृशं सुलभ तथा दुर्लभ इति द्वयोः शब्दयोः अत्र आदौ सिद्धिः दर्शिता वर्तते। परन्तु तत्र प्रक्रियायां किञ्चित् काठिन्यम् आगच्छति। तत् किमिति चेत् तत्र सप्तमाध्यायस्य प्रथमपादे उपसर्गात् खल्घयोः इति किञ्चित् सूत्रं वर्तते। अत्र निर्दिष्टमस्ति उपसर्गात् खल्घयोः। अस्मिन् सूत्रे खल् इति प्रत्ययः अस्ति। लभ इति धातोः विषये इदं सूत्रम्। अस्य सूत्रस्य कः अर्थः? उपसर्गस्य उपस्थितौ लभधातोः यदा खल् प्रत्ययः विधीयते तदा तत्र नुमागमः भवति, नकारस्य आगमः भवति। एतादृशं कुर्मश्चेत् लभ प्लस् अ इत्यत्र नुमागमे कृते सुलम्भ दुर्लम्भ इति रूपं भवेत्। परन्तु तत्र नुमागमः नैव श्रूयते, सुलभ दुर्लभ इत्येव रूपं साधुत्वं प्राप्नोति। तस्य कारणं, तस्य स्पष्टीकरणं, तदर्थं सूत्रमपि पाणिनिना एव विरचितमस्ति। तस्मात् अग्रे एव विद्यमानं सूत्रं न इत्युक्ते निषेधः, न सुदुर्भ्यां केवलाभ्याम्। केवल इत्युक्ते एकः एव सः उपसर्गः। कः? सु इति एकः एव उपसर्गः भवति। इत्युक्ते अन्येन उपसर्गेण सह न विद्यते, केवलं सु इति उपसर्गः विद्यते। नो चेत् दुर् इति उपसर्गः केवलः विद्यते, तर्हि तत्र नुमागमः न भवति
इति पाणिनिना एव स्पष्टीकृतमस्ति। एतयोः द्वयोः अपि सूत्रयोः निर्देशः भवतां पुस्तके अस्मिन् पाठे कृतः अस्ति। पश्यामः। वस्तुतस्तु सोपसर्गलभधातोः खल् प्रत्ययः क्रियते चेत् उपसर्गात् खल्घयोः इति सूत्रेण नुमागमः भवेत्। परन्तु यदि केवलं सु नो चेत् केवलं दुर् इति उपसर्गः अस्ति चेत् न सुदुर्भ्यां टाइपिंग मिस्टेक न सुदुर्भ्यां केवलाभ्याम इति सूत्रेण अयं नुमागमः निषिध्यते न भवति इति आशयः। अतएव सुलभ तथा दुर्लभ इत्यत्र नुमागमः न भवति। अस्मिन् सूत्रे केवलाभ्याम इति उक्तमस्ति। अतः सु इति उपसर्गेण सह अन्यः अपि कश्चन उपसर्गः विद्यते तर्हि नुमागमः अवश्यं भवति। यथा अतिशयेन सुलभम् इति वदामश्चेत् अति इति अन्यः उपसर्गः अपि तत्र दृश्यते। अति प्लस सु प्लस लभ प्लस खल इत्यत्र नुमागमे कृते अतिसुलम्भ इति मकारस्य श्रवणं भवति। अनेनैव प्रकारेण अतिशयेन दुर्लभम् एक्स्ट्रीम्लि डिफिकल्ट अतिशयेन दुर्लभम् इत्यत्रापि अतिदुर्लम्भ इति शब्दः प्रयुज्यते। अतः सुलभ दुर्लभ इति द्वौ शब्दौ तत्र अतिशयेन इति वदामश्चेत् अतिसुलम्भ अतिदुर्लम्भ इति नुमागमसहितौ अपरौ द्वौ शब्दौ इति अत्र आशयः। परन्तु अस्माभिः भाषायाम् अतिसुलभ इति शब्दः अपि प्रयुज्यते। वस्तुतस्तु सूत्रस्य आधारेण अतिसुलम्भ इति सिद्ध्यति। परन्तु अस्माभिः बहुवारम् इदं कार्यं तु अतिसुलभम् इदं कार्यम् अतिदुर्लभम् अनेन प्रकारेण अतिसुलभ अतिदुर्लभ इति नुमागमं विना अपि प्रयोगः क्रियते। सः प्रयोगः अपि साधु अस्ति इति सिद्धान्तकौमुद्याम् अत्र प्रतिपादितम् अस्ति। अस्मिन्नेव सूत्रे न सुदुर्भ्यां केवलाभ्याम् अस्मिन् सूत्रे सिद्धान्तकौमुद्यां किमुच्यते? कथं तर्हि अतिसुलभम् अतिदुर्लभम् इति प्रश्नं कृत्वा सः अग्रे स्पष्टीकरणं ददाति। यदा सु अति कर्म प्रवचनीयौ तदा भविष्यति इति तत्र तस्य स्पष्टीकरणम्। किञ्चित् क्लिष्टः विषयः, अतः इदानीं ध्यानं दत्त्वा श्रूयताम्। तत्र प्र परा अप सम इत्येते सर्वे शब्दाः ये सन्ति तेषाम् उपसर्गः इति संज्ञा भवति क्रियायाः योगे। उपसर्गः क्रियायोगे इति सूत्रम् इति सर्वैः ज्ञायते। तत्र मया सूत्रमपि अत्र निर्दिष्टम् अस्ति। उपसर्गाः क्रियायोगे इत्यनेन सूत्रेण एतेषां सर्वेषां केषां प्रपरा अप इत्येते सर्वे प्रादयः इति नाम्ना ज्ञायन्ते तेषाम् उपसर्गः इति संज्ञा भवति। परन्तु कुत्रचित् केषुचित् स्थलेषु तत्र क्रियायोगः नास्ति इति मत्वा इति स्वीकृत्य एतेषां सर्वेषां कर्म प्रवचनीय इति काचित् भिन्ना संज्ञा विधीयते। मूलरूपेण तु तेषाम् उपसर्ग इति संज्ञा अस्ति, परन्तु एतेषां विशिष्टासु स्थितिषु कर्म प्रवचनीय इति संज्ञा भवति। कानिचन उदाहरणानि ददामि। प्रायेण एतानि उदाहरणानि अपरिचितानि स्युः, तथापि श्रूयन्ताम्। अनुहरिं सुराः इति उच्यते। सुराः इत्युक्ते अन्ये देवाः अनुहरिं, they are less important, secondary than Lord Vishnu. Lord Vishnu is most important, अन्ये सर्वे secondary सन्ति। अनुहरिं सुराः नो चेत् उपहरिं सुराः।
एतयोः वाक्ययोः विद्यमानः अनु इति शब्दः उप इति शब्दः उपसर्गसंज्ञकः नास्ति, अपि तु तस्य कर्मप्रवचनीय इति काचित् भिन्ना संज्ञा भवति। अन्यदेकम् उदाहरणं सुस्तुतं, बहु उत्तमरूपेण स्तुतं, नो चेत् अतिशयेन स्तुतं, the praise has been done by crossing the boundary, सुस्तुतं, अतिस्तुतम् इत्यत्र अपि यद्यपि स्तु इति तत्र क्रिया अस्ति, तथापि विशिष्टानां सूत्राणां साहाय्येन तत्र सु तथा अति इत्येतयोः द्वयोः शब्दयोः कर्मप्रवचनीयम् इति संज्ञा भवति। इयं कर्मप्रवचनीयम् इति संज्ञा उपसर्गः इति संज्ञां बाधते। तत्र यैः व्याकरणं किञ्चित् अधीतं तैः प्रायेण इदं ज्ञातं स्यात्। अत्र सर्वत्र एकसंज्ञाधिकारः प्रवर्तते, आकडारादेका संज्ञा। अतः अस्मिन् अधिकारे विद्यमाना एका संज्ञा या परा अनवकाशा च सा पूर्वां संज्ञां सम्पूर्णरूपेण बाधते। अतः अत्र कर्मप्रवचनीयसंज्ञा पूर्वम् उक्ताम् उपसर्गसंज्ञां सम्पूर्णरूपेण बाधते। अतः अत्र अतिसुलभम् अतिदुर्लभम् इत्यत्र अति इति शब्दस्य कर्मप्रवचनीयसंज्ञा भवति इति उक्त्वा तत्र नुमागमः निषिध्यते। यतः एकवारम् अति इत्यस्य कर्मप्रवचनीयसंज्ञा भवति चेत् तत्र एकः एव उपसर्गः, एकः एव दुर् नो चेत् सु इति उपसर्गः, तर्हि तस्य उपस्थितौ न सुदुर्भ्यां केवलाभ्याम् इति नुमागमः तादृशः अपि निषिध्यते इति उक्त्वा अत्र नुमागमस्य निषेधः कथञ्चित् ज्ञापितः, कथञ्चित् तस्य साधुत्वं प्रतिपादितं दृश्यते। पश्यामः, अति प्लस् सु प्लस् लभ प्लस् खल, पूर्वं किमासीत्? सुलभ खल इति आसीत्। इदानीम् अति इति तस्मात् पूर्वम् अस्माभिः स्थापितम्। इत्यत्र अति इति उपसर्गः नास्ति, अपि तु तस्य अतिरतिक्रमणे च इति सूत्रेण कर्मप्रवचनीयसंज्ञा भवति। अतिरतिक्रमणे च इति सूत्रं तत्रैव कर्मप्रवचनीयसंज्ञायाः किञ्चित् अनन्तरम् अत्र कर्मप्रवचनीयाः इति अस्ति, तस्मात् अनन्तरम् अतिरतिक्रमणे च इति सूत्रं विद्यते। अति इति शब्दस्य अतिक्रमणं, क्रॉसिंग द लिमिट, गोइंग बियॉन्ड बाउंड्री इत्यस्मिन् अर्थे कर्मप्रवचनीय संज्ञा भवति इति आशयः। अतः अतिशयेन सुलभम्, इट्स एक्स्ट्रीमली इजी बियॉन्ड ऑल इमेजिनेशंस, अतिशयेन सुलभं, सुलभे अपि अतिक्रमणम् इत्यत्र अतिसुलभम् इति भवति। इदानीम् अत्र केवलम् एकः उपसर्गः अस्ति, अति इति कर्मप्रवचनीयसंज्ञकः, तस्य उपसर्गत्वं नास्ति। कर्मप्रवचनीयसंज्ञायां जातायाम् आकडारादेका संज्ञा इति एकसंज्ञाधिकारात् उपसर्गसंज्ञायाः निषेधः भवति। अतः अत्र किं किमस्ति? एकः कर्मप्रवचनीयः, अपरः उपसर्गः, तृतीयः धातुः, चतुर्थः प्रत्ययः। अनेन प्रकारेण एकः एव अत्र उपसर्गः अस्ति इति मत्वा न सुदुर्भ्यां केवलाभ्याम् इत्यनेन अत्र नुमागमस्य निषेधः सम्भवति। अनेन प्रकारेण अतिसुलभ अतिदुर्लभ इति शब्दस्य साधुत्वं सम्भवति। किञ्च कुत्रचित् सुदुर्लभ इति शब्दः अपि श्रूयते। सु तथा दुर् द्वयोः अपि प्रयोगं कृत्वा सुदुर्लभ इति शब्दः अपि श्रूयते। सो इट इज कॉम्प्लेक्स, बट इट इज अ कॉम्प्लेक्स इन अ गुड वे, सुदुर्लभम्। सो सुदुर्लभ इति शब्दः अपि श्रूयते। तत्रापि वस्तुतः उपसर्गद्वयमस्ति, केवलं नास्ति। केवलं सु इति नास्ति, केवलं दुर् इति नास्ति। अतः तत्रापि नुमागमः भवेत्। तत्रापि इयमेव युक्तिः प्रयुज्यते। सु इति उपसर्गः नास्ति, अपि तु कर्मप्रवचनीयः अस्ति।
तत्र सुः पूजायाम् इति सूत्रेण अस्मात् सूत्रात् पूर्वमेव विद्यते अतिरतिक्रमणे च इति 95 तस्मात् पूर्वं सुः पूजायाम् इति सूत्रेण तत्र पुनरेकवारं कर्म च प्रवचनीयसंज्ञा भवति शोभनं दुर्लभं पूजा मीन्स you praise it, you say it is good. So durlabhatve api sadhuta, it is appropriately complex. Shobhanam durlabham durlabhatve api sadhuta iti sudurlabham iti prayogah atra sangacchate. अत्रापि किमस्ति सु इत्यस्य कर्म प्रवचनीय संज्ञा भवति दुर् इत्यस्य तु उपसर्ग संज्ञा अस्ति अनेन प्रकारेण अत्र केवलम् एकः एव उपसर्गः अतः अत्र पुनरेकवारं न सुदुर्भ्यां केवलाभ्याम् इति नुमागमः निषिध्यते अनेन प्रकारेण अतिसुलभ अतिदुर्लभ सुदुर्लभ इत्येतेषु सर्वेषु अपि शब्देषु नुमागमस्य निषेधस्य साधुत्वं ज्ञापयितुं शक्यते तत्र अग्रे अस्मिन् लेखे कश्चन अन्यः शास्त्रविषयः क्लिष्टः एव शास्त्रविषयः उक्तः अस्ति तत्र न सुदुर्भ्यां केवलाभ्याम् इति सूत्रं स्वीकृत्य अस्य सूत्रस्य विषये चिन्तनं कृतमस्ति तत्र अस्मिन् सूत्रे किमुच्यते न सुदुर्भ्यां केवलाभ्याम् केवल इत्युक्ते किम् ओन्ली तदेव इति अर्थः इदानीम् अतिसुलभ खल इत्यस्मिन् प्रयोगे सु इति केवलः कुत्र अस्ति अति इत्यनेन सह अस्ति खलु इति पूर्वपक्षिणः प्रश्नः तत्र दत्तः अस्ति अत्र सूत्रे न सुदुर्भ्यां केवलाभ्याम् उपसर्गाभ्याम् इति नोक्तम् what is written over here only su should be present whether it is upasarga karma pravachaniya or anything else is immaterial केवलं सु अस्ति वा केवलं सु नास्ति अति इत्यनेन सह सः सु विद्यते अतः अत्र सु तथा अन्यस्मिन्नपि उदाहरणे दुर् इति केवलं नास्ति किञ्चित् कश्चन अन्यपदार्थः तत्र अवश्यं विद्यते इति उक्त्वा अत्र नुमागमः अवश्यं भवेत् किमर्थं भवेत् केवलं सु ओन्ली ऑल अलोन सु तथा दुर् इति अस्ति चेदेव नुमागमः न भवति इति पूर्वपक्षिणः मतम् अन्यत् किमपि अस्ति कर्म प्रवचनीयः भवेत् गतिसंज्ञकः भवेत् अडागमः भवेत् उपसर्गः किमपि भवेत् अन्यत् किमपि अस्ति चेत् तत्र सु तथा दुर् इत्यस्य केवलत्वं विनश्यति अतः अत्र सु तथा दुर् इति एतौ शब्दौ केवलौ न स्तः इति मत्वा अत्र सुदुर्भ्यां केवलाभ्याम् इति निषेधः अपि न प्रवर्तेत अनेन अत्र अवश्यमेव नुमागमः स्यात् इति तत्र पूर्वपक्षिणः कश्चन प्रश्नः प्रतिपादितः अस्ति अतः अत्र अस्मिन्नेव लेखे अग्रे किमुच्यते न सुदुर्भ्यां केवलाभ्याम् इत्यत्र केवल इति शब्दः अस्ति अतः कर्म प्रवचनीय संज्ञायां सत्याम् अपि अति प्लस सु प्लस लभ प्लस खल इत्यत्र नुमागमः अवश्यं भवेत् यतः न सुदुर्भ्यां केवलाभ्याम् इति सूत्रं नैव प्रवर्तेत यतः तत्र केवलं सु इति नास्ति इति तत्र पूर्वपक्षिणः आशयः पूर्वपक्षी इत्युक्ते द क्वेश्चनेर् अस्माकं शास्त्राणि सर्वाणि चर्चारूपेण निर्दिष्टानि सन्ति तत्र पूर्वपक्षी कञ्चन प्रश्नं करोति तदनन्तरम् उत्तरपक्षी नो चेत् सिद्धान्ती तस्य प्रश्नस्य उत्तरं ददाति अनेन प्रकारेण अत्र पूर्वपक्षिणा कः प्रश्नः कृतः इति चेत् सु
इत्यस्य केवलत्वं नास्ति, अतः अत्र न सुदुर्भ्याम् इत्यनेन नुमागमस्य निषेधः न भवति, अत्र नुमागमः अवश्यं भवेत् इति प्रश्ने कृते तन्न एतादृशं नैव चिन्तनीयम् इति पदमञ्जर्याम् अपि स्पष्टीकृतमस्ति। काशिकायाः व्याख्यानं पदमञ्जरी, न्यासे काशिकायाः अन्यत् व्याख्यानं न्यासः, तत्रापि स्पष्टीकृतमस्ति। तत्र पदमञ्जरीकारस्य सर्वाणि वाक्यानि, न्यासकारस्य चापि सर्वाणि वाक्यानि, क्लिष्टः शास्त्रविषयः भवतां पुस्तके उपस्थापितः वर्तते, अतः तस्यापि अध्ययनं करणीयम्। तत्र आदौ सरलरूपेण स्पष्टीकरोमि, तदनन्तरं व्याख्यानम् अपि पश्यामः। तत्र पूर्वपक्षिणा इयं शङ्का, अयं संशयः, अयं प्रश्नः उपस्थाप्यते। तदनन्तरं सिद्धान्ती उत्तरपक्षी तस्य कथं स्पष्टीकरणं करोति इति चेत् सः किं वदति? एकम् उदाहरणम् आदौ वदति। देवदत्तः केवलः आगच्छेत् इति वदामश्चेत् तत्र यज्ञदत्तः नो चेत् विष्णुशर्मा न आगच्छेत् इति आशयः अवश्यमस्ति। परन्तु देवदत्तः केवलः आगच्छेत् इत्युक्ते देवदत्तेन सह तस्य कारयानं नो चेत् तस्य किमपि पेन् अस्ति, तस्य वस्त्राणि सन्ति, तानि सर्वाणि आगच्छन्ति किल। देवदत्तः केवलः आगच्छेत् इत्यस्मिन् वाक्ये विद्यमानः केवल इति शब्दः कारयानस्य नो चेत् लेखन्याः अङ्कन्याः निर्देशं न करोति, अपि तु देवदत्तसदृशः कश्चन यज्ञदत्तः तस्य निषेधं करोति। केवलः देवदत्त आगच्छेत् इत्यत्र कारयानं मास्तु इति अर्थः नास्ति, अपि तु यज्ञदत्तः मास्तु, सजातीयः मास्तु इति अर्थः वर्तते। अतः न सुदुर्भ्यां केवलाभ्याम् इत्यस्मिन् सूत्रे विद्यमानः केवल इति शब्दः उपसर्गस्यैव विषये प्रवर्तते। सु इति केवलः उपसर्गः भवेत्। अन्यत् कर्मप्रवचनीय सम्यकं भवेत् चेत् तत्र न दोषः। यथा देवदत्तेन सह कारयानम् आगच्छति चेत् तत्र न दोषः। अनेनैव प्रकारेण सु इति उपसर्गेण सह अति इति कर्मप्रवचनीयं भवति चेत् न दोषः, परन्तु तत्र अन्यः उपसर्गः न भवेत् इति आशयः। अतः अत्र पदमञ्जर्यां किमुच्यते? केवल शब्दः शब्दोपात्ताद्, by the mere virtue or definition of that word, अन्यस्य सजातीयस्य अभावम् आचष्टे वदति, स्पष्टीकरोति, निर्दिशति इति अर्थः। केवल इति शब्दः by the virtue of the definition of that word अन्यस्य सजातीयस्य तादृशस्यैव शब्दस्य, विषयस्य, पदार्थस्य, वस्तुनः वा अभावस्य निर्देशं करोति। अन्यस्य विजातीयवस्तुनः विषये किमपि न वदति। यथा हि अत्र कारिकाद्वयं, श्लोकद्वयम् अस्मिन् सन्दर्भे उक्तमस्ति। केवलाभ्याम् इह एताभ्यां प्रवेष्टव्यम् इति रीते अन्यस्य पुरुषस्यैव प्रवेशः प्रतिषिध्यते। केवलं देवदत्तः यज्ञदत्तः इत्येतौ एव आगच्छेताम्। देवदत्तः आगच्छेत्, यज्ञदत्तः आगच्छेत्, केवलं यज्ञदत्त देवदत्तौ एव आगच्छताम् इति यदा वदामः तदा कश्चन अन्यः राजवर्मा इति पुरुषः, तस्य प्रवेशः प्रतिषिध्यते। अन्यस्य पुरुषस्यैव प्रवेशः प्रतिषिध्यते। तस्य देवदत्तस्य सकाशे कश्चन शुकः अस्ति, पेट् पैरट, तर्हि शुकेन सह सः आगन्तुं शक्नोति। अतः न शुकादेः, तस्य समीपे यत्किमपि वस्तु विद्यते तस्य निषेधः नास्ति। तथैव इह अपि, अस्मिन् सूत्रे अपि परस्परयुतौ इमौ एकाकिनौ इत्युक्ते अपि प्लस् सु
इत्यत्र सु इति अवश्यम् एकाकी अस्ति। किमर्थं? विजातीयसहितः अस्ति। अति इत्यस्य उपसर्गसंज्ञा न भवति, तस्य केवलं कर्मप्रवचनीयसंज्ञा भवति। अतः कर्मप्रवचनीयसंज्ञायां सत्यां सु इत्यस्य केवलम् एकस्यैव उपसर्गसंज्ञा वर्तते। अतः विजातीयसहितः सु इति उपसर्गः केवलः एव। अतः अति प्लस सु इत्यत्र केवलत्वं, सु इत्यस्य केवलत्वम् अवश्यं वर्तते। अतः अत्र सुदुर्लभं, सुलभं, दुर्लभम्, अतिसुलभम्, अतिदुर्लभम् इत्येतेषु उदाहरणेषु नुमागमः नैव प्रवर्तते इति आशयः। अस्मिन्नेव विषये न्यासे अपि शास्त्ररूपेण यत्किमपि उक्तमस्ति तत् पश्यामः। इदानीं शनैः शनैः पठामि, अयमेव विषयः भवद्भिः प्रायेण अस्य अवगमनं झटिति भवेत्। पश्यामः, कथं पुनः कर्म प्रवचनीयस्य, टाइपो अस्ति, प्रवचनीयस्य, कथं पुनः कर्म प्रवचनीयस्य हि तस्य अपि केवलत्वम् उपपद्यते। सु इति कर्म प्रवचनीयेन सह अस्ति, तर्हि तस्य केवलत्वं कथम् इति प्रश्नः। एवं मन्यते इति उत्तरम्। केवलग्रहणात् स्वशब्दोपात्ताद् अन्यत् तुल्यजातीयम् एव व्यवच्छेद्यम्। तुल्यजातीयस्य निषेधः अस्ति। देवदत्तः केवलः इति केवलं यज्ञदत्तादीनां निषेधः, देवदत्तस्य शुकस्य निषेधः नास्ति। अतः विजातीयं न व्यवच्छेद्यते इति आशयः। तथा हि केवलाभ्यां देवदत्तयज्ञदत्ताभ्यां प्रवेष्टव्यम् इति वदामश्चेत् विष्णुशर्मा विष्णुमित्रः न आगच्छेत्, अन्येनैव तुल्यजातीयेन विष्णुमित्रादीना सहितौ न तौ प्रविशतः, परस्परेण विजातीयेन। तस्य देवदत्तस्य सकाशे कर्कटः अस्ति, तर्हि तेन सह सः गन्तुं शक्नोति। कर्कटादीना सहितौ प्रविशतः एव। अत एव अन्य उपसर्गरहिताभ्याम् इत्यनेन तुल्यजातीयनिवृत्त्यर्था केवलग्रहणस्य दर्शिता। अन्य उपसर्गरहितः इति केवलशब्दस्य अर्थः अन्यशब्दरहितः इति अस्य अर्थः नास्ति। अनेन प्रकारेण अत्र केवलशब्दस्य सूक्ष्मः शास्त्रीयः अर्थः प्रतिपादितः वर्तते। इत्थम् अस्मिन् पाठे न सुदुर्भ्यां केवलाभ्याम् इति सूत्रस्य समग्ररूपेण विवेचनं कृतमस्ति। अपि च तत्र सुलभः, दुर्लभः, अतिसुलभः, अतिदुर्लभः, सुदुर्लभः इत्येतेषां सर्वेषां शब्दानां साधुत्वं प्रतिपादितमस्ति। कर्मप्रवचनीयसंज्ञायाः विषये अपि उक्तम् अस्ति। गहनाः एते सर्वेऽपि विषयाः अत्र क्रमेण प्रतिपादिताः वर्तन्ते। अत्रैव युष्माकं पुस्तके विद्यमानस्य एकाधिकद्विशततमस्य पाठस्य अध्ययनं समाप्तम्। भाषापाकः द्वितीयः इत्यस्मिन् पुस्तके विद्यमानः षडशीत्यधिकशततमः पाठः कर्तरि क्त प्रत्ययस्य विषये प्रतिपादयति। क्त प्रत्ययः सामान्यरूपेण कर्मणः निर्देशार्थं प्रयुज्यते। यथा रामेण पाठः पठितः, कृष्णेन फलं खादितम्। परन्तु विशिष्टासु स्थितिषु अयं क्त प्रत्ययः कर्तरि अपि भवति। भाषापाकः प्रथमः इत्यत्र अपि अयं विषयः प्रतिपादितः आसीत्, अतः सर्वेषां परिचयस्य एव अयं विषयः।
तत्र गत्यर्था कर्मक श्लिशशीं स्थास जनरुहजीर्यतिभ्यश्च इति सूत्रं गत्यर्थकाः ये धातवः अकर्मकाः ये धातवः नो चेत् केचन विशिष्टाः धातवः हरिः लक्ष्मीम् आश्लिष्टः शेषम् अधिशयितः अत्र श्लिश अस्ति शीङ् अस्ति आस अस्ति इत्येते भिन्नाः धातवः एतेषां विषये क्त प्रत्ययः कर्त्रर्थे अपि भवति अतः रामः ग्रामं गतः इति प्रयोगः अपि साधुत्वं प्राप्नोति रामेण ग्रामः गतः इति प्रयोगः अपि साधु परन्तु रामः ग्रामं गतः इति प्रयोगः अपि साधु इति अत्र आशयः इयं तु सर्वा पीठिका आसीत् अस्मिन् पाठे किं पाठ्यते इति चेत् तत्र विशिष्टानां धातूनां विषये कर्तरि क्त प्रत्ययस्य विषये किञ्चित् चिन्तनं कृतम् अस्ति तत्र आदौ अत्र गरुडम् आरूढः इत्यत्र रुह इति धातुः वर्तते अत्र अस्ति स्थास जन रुह इति अस्ति अत्र रुह इति धातुः विद्यते सः अस्मिन् सूत्रे अस्ति अतः तस्य सम्बन्धी क्त प्रत्ययः कर्तरि अपि भवति हरिः गरुडम् आरूढः इति उदाहरणं हरिणा गरुडः आरूढः इति अपि अवश्यं भवति परन्तु कर्तरि अपि भवति हरिः गरुडम् आरूढः इति भवति इत्यस्मिन् विषये किञ्चित् अत्र विषयः उक्तः अस्ति प्रतिपादनं कृतम् अस्ति किञ्चित् चिन्तयामश्चेत् हरिः गरुडम् आरूढः probably sat on the garuda अत्र गत्यर्थका क्रिया अपि वर्तते he stands up from his place and goes and sits there तत्र गमनक्रिया अपि अस्ति अतः वस्तुतः गत्यर्थ इति निर्देशेनैव अत्र कर्तरिक्त प्रत्ययः सम्भवति तथापि अस्मिन् सूत्रे रुह इति धातुः पृथग्रूपेण स्थापितः अस्ति अस्य कः अर्थः इति चेत् रुह इति धातुः गत्यर्थकः न स्वीक्रियते इति अर्थः सो कः धातुः गत्यर्थकः कः गत्यर्थकः नास्ति इत्यत्र फैन् बाउण्ड्री वर्तते तत्र पण्डितानाम् अपि मतभेदाः सन्ति परन्तु रुह धातोः विषये इदं स्पष्टरूपेण ज्ञातुं शक्यते यदि अयं धातुः गत्यर्थकः अस्ति इति वदामः तर्हि गत्यर्थकर्मक इति सूत्रे गति इत्यस्य निर्देशेनैव तस्य ग्रहणे जाते रुह धातोः पुनः ग्रहणं व्यर्थं स्यात् अतः रुह इति धातोः गतिभिन्नः अर्थः स्वीक्रियते बालमनोरमायाम् उपरि आक्रान्तवान् इति तत्र से रेज्ड और जम्प्ड ऑन द टॉप इति अर्थः दत्तः अस्ति तत्र वस्तुतः जम्प इत्यत्रापि गतिः अस्ति परन्तु कथञ्चित् तत्र अर्थभेदः प्रदर्शनीयः इति चिन्तयित्वा उपरि आक्रान्तवान् इति तत्र बालमनोरमायाम् अर्थः दत्तः अस्ति अनेन प्रकारेण रुह इति धातोः गतिभिन्नत्वं गत्यर्थकभिन्नत्वम् अत्र प्रतिपादितं वर्तते तत्र चिन्तितः द्वितीयः धातुः आप इति धातुः प्र उपसर्गपूर्वकः आप इति धातुः तस्य अपि कर्तरि प्रयोगः भवति गङ्गां प्राप्तः रामः गङ्गां प्राप्तः राम रीच्ड टू गङ्गा सो रामः गङ्गां प्राप्तः इति प्रयोगः साधु अस्ति इदानीम् आप इति धातु अत्र अस्याम् आवल्यां श्लिश शीं स्था इत्यत्र नास्ति तर्हि रामः गङ्गां प्राप्तः इति प्रयोगः कथं साधु इति चेत् गत्यर्थकत्वात् इति उत्तरम् अतः प्र आप इति धातुः गत्यर्थकरूपेण स्वीक्रियते किमर्थमिति चेत् गति इति धातोः कः धात्वर्थः उत्तरदेशसंयोगानुकूलव्यापारः गम् धातोः धात्वर्थः
उत्तरदेश अन्यप्रदेश तेन सह मनुष्यस्य संयोगः भवति। एकस्मात् स्थलात् बहिः गत्वा अन्येन स्थलेन सह संयोगः भवति तद्गमनम् इति आशयः। अतः तत्र उत्तरदेशस्य प्राप्तिः अस्ति इति चिन्तयित्वा देवदत्तः गङ्गां प्राप्तः इत्यत्र गत्यर्थकत्वं स्वीकृत्य अयं प्रयोगः साधुत्वं प्राप्नोति। अत एव प्राप्ता गङ्गा येन इति सिद्धान्तकौमुद्यां कर्मणि निर्देशः दीयते। तत्र आदौ सर्वत्र कर्तरि निर्देशं दत्वा पक्षे विकल्पेन कर्मणि निर्देशः अपि भवति, क्त प्रत्ययेन कर्मणि निर्देशः अपि भवति इति उक्त्वा तत्र गत्यर्थकस्य उदाहरणं प्राप्ता इति सिद्धान्तकौमुद्यां दत्तमस्ति। तत् किमर्थमिति चेत् सिद्धान्तकौमुदीकारस्य मतेन अपि प्र उपसर्गपूर्वकः आप इति धातुः गत्यर्थेषु एव परिगण्यते। अयमेव विषयः तत्र तत्त्वबोधिन्याम् अपि निर्दिष्टः अस्ति। व्याप्तिः अपि गतिशब्देन विवक्षिता इति अत्र तत्त्वबोधिनीकारः वदति। अनेन प्रकारेण अत्र आप इत्यस्य प्र उपसर्गपूर्वकस्य आप इत्यस्य धातोः गत्यर्थकत्वं स्वीकृतमस्ति। तत्र तृतीयः कश्चन धातुः श्रिय सेवायां टू गो in the refuge of or to do the seva of इति धातुः अपि गत्यर्थकरूपेण स्वीक्रियते। अत एव कृष्णं श्रितः इति प्रयोगः कर्तरि अस्ति तथापि साधुत्वं प्राप्नोति। कृष्णं श्रितः इति प्रयोगः साधु अस्ति इति अस्माभिः कथं ज्ञायते इति चेत् समासप्रकरणे द्वितीया तत्पुरुषसमासस्य यत् सूत्रं द्वितीया श्रितातीतपतितगतात्यस्तप्राप्तापन्नैः अस्मिन् सूत्रे श्रित इति शब्दः द्वितीयान्तेन समस्यते इति उच्यते। इत्युक्ते श्रित इति कर्तरिरूपं तत् द्वितीयान्तेन कर्मपदेन सह समस्यते इति अर्थः। अतः अस्मिन् सूत्रे श्रित इति ग्रहणमेव अस्य ज्ञापकं। तत्रापि कृष्णं श्रितः कृष्णश्रितः इति उदाहरणं दीयते। अतः श्रिय इत्यत्र यद्यपि गतौ इति नास्ति तथापि श्रिय श्री य इत्यस्य इत्संज्ञा लोपः भवति। श्री इति धातुः अपि गत्यर्थकरूपेण एव स्वीक्रियते। बालमनोरमायाम् अयं विषयः तत्र स्पष्टीकृतः अस्ति। श्रयतेः गतिविशेषार्थकत्वात् विशिष्टरूपेण तत्र गति इत्यस्य विशिष्टः भेदः अस्ति इति आशयः। गत्यर्थाकर्मक इति सूत्रेण तत्र कर्तरिक्तः भवति। अनेन प्रकारेण कृष्णं श्रितः इत्यत्र से रामः कृष्णं श्रितः इत्यत्र श्रितः इति कर्तरिक्तप्रयोगः पुनरेकवारं गत्यर्थकम् अस्य स्वीकृत्य साधुत्वं प्राप्नोति। तत्र पुस्तके विद्यमानः चतुर्थः धातुः नम। नम प्रभत्वे शब्दे टू बो डाउन टू क्रिएट सल्यूट इति धातुः पुनरेकवारम् अस्य गत्यर्थकत्वं शरणदेवेन दुर्घटवृत्तौ निर्दिष्टमस्ति। दुर्घटवृत्ति इति व्याकरणस्य कश्चन ग्रन्थः येषां शब्दानां सिद्धिः कठिना अस्ति तेषां शब्दानां सिद्धिः व्याख्यानेन सह तस्मिन् ग्रन्थे प्रतिपाद्यते। अतः दुर्घटवृत्तिः इति अस्य नाम। अस्मिन् ग्रन्थे नम इति धातोः अपि गत्यर्थकत्वं प्रतिपादितम् अस्ति। तत्र एकम् उदाहरणमपि दीयते। सोमनाथबन्धुम् अहं नतः। अहं नतः इत्यत्रापि नमस्करोति इत्युक्ते मे बी यू बेंड डाउन, यू मूव योर हैंड्स, यू ब्रिंग देम टुगेदर, यू ऑफर फ्लावर्स। कथंचित् तत्र गतिः अस्ति इति उक्त्वा नम इति धातोः पुनरेकवारं गतौ इति अर्थः नास्ति तथापि गत्यर्थकत्वम् अत्र शरणदेवेन प्रतिपादितमस्ति। किञ्च वैशेषिकाः षट्सु आस्तिकदर्शनेषु अन्यतमं वैशेषिकदर्शनं। तत्र वैशेषिकाः अपि नमनम्
इति गतेः एव भेदरूपेण स्वीकुर्वन्ति भ्रमण कुञ्चन सो भ्रमण रोम अराउंड कुञ्चन कॉन्ट्रैक्ट प्रसारण एक्सपैंड ऊर्ध्वज्वलन नमन and so on इति सर्वे गति विशेषाः सन्ति different types of movements roaming around contracting expanding namanam going up and so on are all gati visheshaha iti atra ashayah अनेन प्रकारेण अस्मिन् पाठे चतुर्णां धातूनां चिन्तनं कृत्वा तत्र रुह इति धातुः गत्यर्थकः नास्ति इति स्पष्टीकृतमस्ति अपि च अन्ये त्रयः धातवः आप नो चेत् प्र उपसर्गपूर्वकः आप श्री तथा नम इति त्रयः धातवः गत्यर्थकाः एव सन्ति इति विषयः प्रतिपादितः अस्ति वस्तुतः तु अष्टाध्याय्यां बहवः गत्यर्थकाः धातवः गतौ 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 इति अस्ति केचन गतौ गतौ इति यत्र नोच्यते यथा डयने तरणम् इत्येते अपि गत्यर्थकाः अतः के गत्यर्थकाः धातवः के च न गत्यर्थकाः धातवः इति तत्र सूक्ष्मं चिन्तनं कृतमस्ति पण्डितानां तस्मिन् विषये मतभेदाः वर्तन्ते तस्यैव विषयस्य अत्र किञ्चित् आरम्भं कृत्वा त्रयाणां धातूनां येषाम् अर्थे गतौ गतौ इति नास्ति तेषाम् अपि गत्यर्थकत्वम् आचार्यैः अत्र प्रतिपादितम् अस्ति अनेन प्रकारेण भवतां पुस्तके विद्यमानः 86-अधिकशततमः पाठः समाप्तः भाषापाकः द्वितीयः इत्यस्मिन् पुस्तके विद्यमानः 90-अधिकशततमः पाठः शिक्षकः इति शब्दस्य त्रीन् अर्थान् प्रतिपादयति शिक्षक अस्माकं सामान्यभाषायां तु शिक्षक इति शब्दः आचार्यः टीचर प्राध्यापकः इत्यस्मिन् सन्दर्भे उच्यते सः अपि एकः साधु अर्थः अवश्यमस्ति परन्तु अन्यौ अपि द्वौ अर्थौ तत्र स्तः इति आहत्य त्रयः अर्थाः अत्र अस्मिन् लेखे स्पष्टीकृताः वर्तन्ते तत्र प्रथमः अर्थः शिक्षक इति शब्देन छात्रस्य निर्देशः भवति a student is also called as shikshaka and not in any kind of fancy style like you learn from your students nothing like that tatra vyutpattihi asti शिक्ष इति मूलः भ्वादिगणस्य धातुः विद्योपादाने एक्सेप्टिंग द नॉलेज विद्यायाः ग्रहणं स्वीकारः उपादानम् इत्यस्मिन् सन्दर्भे दानं टू गिव उपादानं टेक इत्यस्मिन् सन्दर्भे शिक्ष इति धातुः प्रयुज्यते अतः धातुपाठे पाठितः शिक्ष इति धातुः वस्तुतः अध्ययनं करोति इत्यस्मिन् अर्थे अस्ति so the basic meaning of shiksha dhatu is to study so shiksha iti धातुः विद्यां गृह्णाति इत्यस्मिन् अर्थे एव प्रयुज्यते अतः शिक्ष इति धातोः णवुल् प्रत्यये कृते यथा पठ इत्यस्य पाठकः भवति एवमेव लेख इत्यस्य लेखकः भवति तथैव शिक्ष इत्यस्य शिक्षकः इति शब्दः सिद्ध्यति same thing you can also see with patha dhatu patha to study इत्यस्य णवुल् प्रत्यये कृते पाठकः मीन्स स्टूडेंट सामान्य रूपेण पाठकः इति शब्दः अध्यापकः इति अर्थे प्रयुज्यते परन्तु स्टूडेंट इत्यस्मिन् अर्थे अपि पाठकः इति शब्दः अस्ति अनेनैव प्रकारेण शिक्ष विद्योपादाने इति शब्दात् णवुल् प्रत्यये कृते शिक्षकः इति छात्रस्य अर्थे शब्दः सिद्ध्यति यः शिक्षते विद्यां गृह्णाति सः शिक्षकः तत्र द्वितीयः अर्थः गुरुः अध्यापकः इत्यस्मिन् अर्थे अपि अयं शब्दः प्रयुज्यते तत्र शिक्ष इत्येव धातोः णिच् प्रत्यये कृते शिक्षी इति आतिदेशकधातुः सिद्ध्यति
विद्यां ददाति इति अर्थः। सो विद्यां गृह्णाति सः शिक्षकः, विद्यां ददाति सः ग्राहयति, सः गुरुः इति अर्थः। अतः गुरुः शिक्षयति, पाठनं करोति इत्यस्मिन् अर्थे शिक्ष धातोः णिच् प्रत्ययः तत्र पुनः णवुल् प्रत्ययः, णिच् प्रत्ययस्य लोपः भवति णेरनीति इति सूत्रम्। अतः शिक्ष प्लस् णवुल् पुनरेकवारं शिक्षकः इति शब्दः सिद्ध्यति। यः शिक्षयति, वन हू टीचेस्, सः अपि शिक्षकः इति अत्र द्वितीयः अर्थः। किञ्च तत्र तृतीयः अर्थः अपि वर्तते। शिक्षा इति वेदाङ्गं किञ्चन अस्ति। शिक्षा, कल्प, ज्योतिष, निरुक्त, छन्द, व्याकरणम् इति षड् वेदाङ्गानि सन्ति। तत्र अन्यतमं वेदाङ्गं शिक्षा इति। तत्र शिक्षा इति ग्रन्थं यः पठति, शिक्षा इति ग्रन्थं यः अधीते, सः अपि शिक्षकः। तत्र क्रमादिभ्यो वुन् इति तद्धितप्रकरणे सूत्रमस्ति। अत्र पश्यामः, स्क्रीन् मध्ये अस्ति। क्रमादयः, तत्र क्रम अस्ति, पद अस्ति, शिक्षा अस्ति, मीमांसा अस्ति, एते सर्वे शब्दाः सन्ति। एतेषां सन्दर्भे तद् अधीते, स्टडीज दैट, तद् वेद, नोज दैट। सो अध्ययनं करोति, नो चेत् अध्ययनं कृतम्, इदानीं तस्मिन् विषये पण्डितः अस्ति। उभयोः अर्थयोः शिक्ष इति शब्दात्, अत्र धातुः नास्ति, शिक्षा इति शब्दात् वुन् इति प्रत्ययः भवति। अतः अत्र शिक्षा इत्यस्मात् वुन् इति प्रत्ययः भवति। तत्र शिक्षा इति भवेत्, अनन्तरम् आकारस्य लोपः भवति, परन्तु प्रारम्भे तु शिक्षा इत्येव भवेत्। शिक्षा इति शब्दात् वुन् इति प्रत्यये कृते शिक्षक इति शब्दः भवति। तस्य कः अर्थः? शिक्षाम् अधीते इत्युक्ते शिक्षाशास्त्रम् अधीते, नो चेत् शिक्षाशास्त्रं वेत्ति, जानाति इति अर्थः। तत्र पण्डितः अस्ति तस्मिन् विषये इति अर्थः। अनेन प्रकारेण शिक्षकः इति शब्दः चतुर्षु अर्थेषु वस्तुतः अत्र पाठितः अस्ति। छात्रः, यः पठति, गुरुः, यः पाठयति, अपि च शिक्षा ग्रन्थं यः अधीते, अपि च शिक्षा ग्रन्थं यः वेत्ति इत्युक्ते जानाति इत्युक्ते तस्मिन् पण्डितः अस्ति इति आशयः। अनेन प्रकारेण शिक्षक इति शब्दः भिन्नेषु अर्थेषु अत्र उपस्थापितः अस्ति। अस्माद् अग्रे शिक्षकः इति शब्दः मालविकाग्निमित्रम् इत्यस्मिन् नाटके अध्यापकरूपेण बहु रमणीये श्लोके अपि एकः प्रयुक्तः वर्तते। अस्मिन् श्लोके शिष्टाक्रिया इत्यस्मिन् श्लोके शिक्षक इति शब्दः विद्यते। अयं श्लोकः अपि भवताम् अध्ययनार्थम् अस्ति। बहु रमणीयः अयं श्लोकः। शिष्टाक्रिया यस्य कस्यचिदात्मसंस्था सङ्क्रान्तिरन्यस्य विशेषयुक्ता, यस्यो भयं साधु स शिक्षकाणां धूरि प्रतिष्ठापयितव्य एव। अत्र शिक्षकः इत्युक्ते अध्यापकः। सर्वोत्तमः अध्यापकः कः, श्रेष्ठतमः अध्यापकः कः इत्यस्मिन् विषये बहु सुन्दरं वर्णनं कृतम् अस्ति। तत्र कालिदासेन किमुच्यते? विषयं स्वीकुर्मश्चेत् तस्मिन् विषये केचन जनाः महापण्डिताः सन्ति, तस्य विषयस्य विद्वांसः, नो चेत् विद्वत्सु अपि उच्चतमाः, परन्तु एते सर्वेपि पण्डिताः। तेषां सकाशे गत्वा मां पाठयतु इति वयं वदामः, तर्हि तस्य विषयस्य सम्यक् रूपेण उपस्थापनं कर्तुं न शक्नुवन्ति। They are real scholars, but they are unable to teach whatever they know. So शिष्टाक्रिया कस्यचित् आत्मसंस्था, they have grasped everything precisely, सर्वं तस्मिन् विषये जानन्ति, परन्तु पाठयितुं न शक्नुवन्ति. So that is one category of people. तत्र अदर एक्स्ट्रीम मध्ये कः अस्ति?
संक्रान्तिः अन्यस्य विशेषयुक्ता। कश्चन अस्ति किञ्चिदेव तेन अधीतं, पण्डितः नास्ति, तेषां सकाशे अपि उपवेष्टुं न शक्नोति, ही इज बेसिकली एन एडवांस स्टूडेंट, सः अपि पठन् अस्ति, किञ्चिदेव अधीतं, परन्तु यत् किमपि अधीतं तत् सम्यक् रूपेण पाठयितुं शक्नोति। संक्रान्तिः ट्रान्स्फर्, संक्रान्तिः अन्यस्य विशेषयुक्ता। अन्यस्य इत्युक्ते ये पंडिताः इदानीम् अस्माभिः दृष्टाः तान् विहाय अन्ये ये सन्ति तेषां किं वैशिष्ट्यं? तेषु केचन जनाः सन्ति सम्यक् रूपेण एडवांस्ड सब्जेक्ट न जानन्ति, परन्तु यत् किमपि बेसिक जानन्ति तत् स्पष्टरूपेण प्रतिपादयितुं, पाठयितुं, ज्ञापयितुं, स्पष्टीकर्तुम् अवश्यं शक्नुवन्ति। अतः अत्र लोके द्विविधाः जनाः दृश्यन्ते। शिष्टा क्रिया कस्यचिदात्मसंस्था स्कॉलर्स, संक्रांतिरन्यस्य विशेषयुक्ता टीचर्स, यस्य उभयं साधु। परन्तु कुत्रचित् केचन जनाः एतादृशाः वर्तन्ते, स्वयमपि विषयं पण्डितानां सदृशम् एव सम्यक् रूपेण क्लिष्टं विषयं जानन्ति, अपि च तत्र संक्रान्तिः स्पष्टीकर्तुम् अपि सम्यक् रूपेण शक्नुवन्ति। यस्य उभयं साधु सः इत्युक्ते तादृशः मनुष्यः शिक्षकाणां धूरी अग्रे परमस्थाने अवश्यं प्रतिष्ठापयितव्यः। तादृशः एव मनुष्यः शिक्षकोत्तमः अस्ति। केवलं जानाति सः शिक्षकोत्तमः नास्ति, केवलं किञ्चित् जानाति परन्तु स्पष्टीकर्तुं शक्नोति सः अपि शिक्षकोत्तमः नास्ति। यस्य उभयं साधु सः शिक्षकाणां धूरी अग्रे उच्चस्तरे प्रतिष्ठापयितव्यः इति अत्र मालविकाग्निमित्रम् इत्यस्मिन् नाटके कालिदासेन शिक्षकस्य, उत्तमस्य शिक्षकस्य वर्णनं कृतम् अस्ति। अयं श्लोकः अपि भवतां पाठे अध्ययनार्थं वर्तते, अतः अत्र मया तस्य स्पष्टीकरणं दत्तम्। अत्रैव युष्माकं पुस्तके विद्यमानस्य 19-शततमस्य पाठस्य अध्ययनं समाप्तं। किञ्च अत्र कृदन्तप्रकरणम् इति द्वितीयं प्रकरणम् अपि अस्माभिः सम्पूर्णरूपेण अधीतम्। सो तत्र एकः प्रश्नः अस्ति, विभज्य is a commonly used ल्यबन्तं, so we need to be careful to remember this. Yes, so विभज्य इति ल्यबन्तं रूपम् अपि अस्ति। सो तत्र प्रश्नः नास्ति, एक कमेंट कृतम् अस्ति, विभज्य इति commonly used ल्यबन्तं, so we need to be careful when we use this. So विभज्य इति शब्दः यत्र यत प्रत्ययरूपेण स्वीक्रियते तत्र विभज्यं नो चेत् विभज्यः नो चेत् विभज्या इति विभक्तिरूपेण सह एव तस्य प्रयोगः भवति। विभज्य इति केवलं विभक्तिप्रत्ययं विना तत्र अव्ययरूपेण ल्यबन्तरूपेण प्रयोगः दृश्यते। ओके, सो Abhyankar ji, I will unmute you now. Please go ahead and ask your question. नाटकं पुस्तके तु नाटकं विक्रमोर्वशीये इति उक्तमस्ति। हा, तद्दोषाय विक्रमोर्वशीयं नाटके नास्ति, मालविकाग्निमित्रं 1.16 तत्र पुस्तकम् उद्घाटयितुं शक्यते, 16th श्लोका इन् द फर्स्ट चैप्टर। सो थैंक यू फॉर पॉइंटिंग। तत्र इदानीं भवता पृष्टम्, अतः अन्यमपि एकं विषयं वदामि। तत्र बाधकानि एव निपातनानि इति परिभाषा मया प्रारम्भे पाठिता, सा अपि अनुचितरूपेण पुस्तके निर्दिष्टा अस्ति। अबाधकानि अपि निपातनानि इति अनुचितरूपेण पुस्तके पाठिता अस्ति, तत्रापि मुद्रणदोषः इत्येव। थैंक यू। धन्योस्मि। धन्यवादः। ओके, तत्र एकः प्रश्नः अस्ति,
गत्यर्थधातूनां कापि आवलिः अस्ति वा? गत्यर्थकधातूनां कापि आवलिः नास्ति। धातुपाठे गतौ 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 इति यत्किमपि अस्ति ते सर्वे गत्यर्थकधातवः, अपि च अन्येपि केचन धातवः तत्र क्रियां दृष्ट्वा गत्यर्थकाः सन्ति इति वदामः। तत्र अपरः प्रश्नः, दुर्घटवृत्ति इति ग्रन्थस्य नाम। दुर्घटवृत्ति इति ग्रन्थः कुत्र लभ्यते? So Durghatavrutti is a phenomenal book. So I'll definitely teach it at some point in time. Really complex prayogas he has just beautifully unfolded using various interpretations of Panini Sutram. Somebody who is interested in core study of Ashtadhyayi, it's a phenomenal book to study. Let's see, I can put it on the website at some point in time. There must be some PDFs available on archive if you are interested. Okay, तत्र एकः प्रश्नः अस्ति, please explain the word karma pravachaniyah. So karma pravachaniya is a specific grammatical term, like you have upasarga or vruddhi or sanyoga. So like that there is a grammatical term called karma pravachaniya. Some words which you in general know as upasargas are actually karma pravachaniyas and not upasargas under certain circumstances. So what are these circumstances? So starting from 1483, a few sutras have been given. In these sutras, these contexts have been specified. So anurlakshane ityatra anu ityasya karma pravachaniya samnya diyate. उपोधिके इत्यत्र उप इत्यस्य कर्म प्रवचनीय संज्ञा दीयते. अपपरिवर्जने इत्यत्र अप इत्यस्य परि इत्यस्य कर्म प्रवचनीय संज्ञा दीयते. आंग इत्यत्र आ इत्यस्य, अभीरभागे इत्यत्र अभि इत्यस्य, अग्रे प्रति इत्यस्य, अधि इत्यस्य, सु इत्यस्य भिन्नानां शब्दानाम् अत्र कर्म प्रवचनीय संज्ञा दत्ता अस्ति. एतेषां सूत्राणाम् अध्ययनं तु अत्र अस्माकं पुस्तकार्थम् अध्ययनार्थं नावश्यकं, परन्तु तत्र प्रश्नः आसीत् केषां केषां शब्दानां कर्म प्रवचनीय संज्ञा भवति. सूत्राणि अत्र मया दर्शितानि. अस्तु, प्रायेण अत्र प्रश्नाः नैव स्युः. So let me close it again by saying that this was an extremely loaded class. Most complex 4 topics I had kept at the end. It's basically going to be tough. You need to read once, twice, thrice, or at least listen to the sessions once, twice, thrice before you can understand this. Astu, samapayamah. येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः. वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्.